नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडा च दुस्सहा राजञ्जायते सततन्द्रणां पीडानाशाय राजेन्द्रनामानि शृणु भास्वतः सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्य सविता सूर्यपूषर्कक्षिग्रगोरवे भगस्वष्टार्यमाहसो हेलिस्तेजो निधिर्हरि दीननाथो दिनकर सप्तसप्तिः प्रभाकर विभावसुरवेदकर्ता वेदांगो वेदवाहनः हरिदश्वकालवक्तर कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथोऽरविन्दाक्ष कालात्मा कश्यपात्मजः भूताशयो ग्रहपति सर्वलोकनमस्कृतः सपाकुसुमसङ्काशो भासवानदितिनन्दनः ध्वान्ते भसिंह सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरसुरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनायश्चर पिता जयः सहस्ररश्मिस्तरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवश्च देवदेवो दिवाकरः धन्वन्तरिर्व्याधिहर्ता दद्रुकुष्ठविनाशनः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः दुःखशोकापहर्ता च कमलाकर आत्मभूः नारायणो महादेवो रुद्रपुरुष ईश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमश्चैव नैऋतो वरुणो नीलः श्रीदेशान इन्दुश्च भौम सौम्यो गुरुकविः शौरिर्विधुन्तुदः केतु कालकालात्मको विभुः सर्वदेवमयो देव कृष्णकामप्रदायकः एतैर्नामभिर्मर्त्यो भक्त्या स्तौति दिवाकरम् सर्वपापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते स न संशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः शान्तिर्भवेत् तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं च नीरुजम् श्रीभविष्यपुराणे आदित्यस्तोत्रं सम्पूर्णम्।